ॐ स्वः हरिः ॐ छन्दः प्रमाः छन्दः प्रतिमाः छन्दो अश्रिवयः छन्दः पङ्क्तिच्छन्दः पुष्टिच्छन्दो बृहतिच्छन्दो नुष्टुप्छन्दो विराटछन्दो गायत्री छन्दस्त्रिष्टुप्छन्दो जगतिच्छन्दः पृथ्वीच्छन्दो तारिक्षन्दो धूच्छन्दः समाच्छन्दो नक्षत्राणि छन्दो वाक्छन्दो मानछन्दः कृतिछन्दो हिरण्यच्छन्दो गौच्छन्दो जाच्छन्दो स्वच्छन्दः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा अम्बे अम्बिके अम्बालिके नमः नयति कश्चन सह सत्यसकः सुभद्रिकाः कापीलवासिनीम् ॐ गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा